అందరికీ పోసుకుంటూ వెళ్ళాం. నమస్కారం ఆచార్య. అభవద్వా దునోతి కర్ణికారం నిర్గంధతయా స్మచేత బాలేందువక్రాణి అవికాసభావాత్ బభుః పలాశాని అతిలోహితాని సద్యో వసంతేన సమాగతానాం నఖక్షతానీవ వనస్థలీనాం సర్వం శృంగారరస అనుకూలమస్తి इति वर्णयति अत्र. इतः पूर्वश्लोके अपि पुष्पाणि विकसितानि सुष्ठु किन्तु गन्धः नास्ति. नाम एकः नायकः अरण्यम् आगच्छति, किन्तु तत्र यदि कापि प्रिया न लभ्यते तर्हि यथा चिंतां प्राप्नोति. वनं सम्यक् वर्तते, किन्तु गन्धदात्री प्रिया नास्ति. अतः प्रिया नास्ति तर्हि तत्सर्वं कथं भवति? बहु क्लेशमयं भवति पुरुषस्य, व्यर्थं भवति इति एतत् सूचनं पूर्वश्लोके. अस्मिन् श्लोके वसंतेन समागताः, वसंतेन समागताः वसंतेन समागतानां वनस्थलीनां वसंतेन वनस्थल्यः अपि आगताः. कथं सन्ति? वनस्थली इत्युक्ते वन वन वनभूमयः. नाम कर्कशाः वनभूमयः मृदुभूमयः भवन्ति. इदानीं वसन्तः आगतश्चेत् पूर्वं कठिनपत्राणि, शुष्कपत्राणि, अन्यपत्राणि, केवलं पत्ररहितानि, शाखारहितानि भवन्ति वनस्थलानि. किन्तु इदानीं सुकुमारीणि उद्यानवनं वत्वा आचार्य. आम्, उद्यानवनानि इव भवन्ति, पत्राणि भवन्ति, पुष्पाणि भवन्ति, सुगन्धानि आगच्छन्ति, गन्धयुक्तानि भवन्ति. एवम् अतः वसन्तेन सह सद्यः समागतानां वनस्थलीनां मध्ये पलाशानि सन्ति. पलाशानि इत्युक्ते पलाशदण्डमिति वदन्ति खलु. पलाशदण्डः भवति खलु. किं वृक्षं ब्रह्मपत्रमित्यपि वदन्ति. ब्रह्मपत्रं मेडि अपि भवति. ब्रह्मपत्रम् इत्युक्ते ब्राह्मणानां पत्राणि, भोजनपत्राणि अपि श्रेष्ठानि. मोदुगु इति मोदु चट्टु. तानि पलाशानि पुष्पाणि. तानि पुष्पाणि अतिलोहितानि, अत्यन्तं रक्तलोहितानि. अतिलोहितानि वनस्थ अनिलोहितानि पलाशानि, पत्राणि आगतानि. पत्राणि इत्युक्ते आकु अपि भवति, रेकु अपि भवति. कमलस्य रेकु भवति, रेकु अपि भवति, आकु अपि भवति. रेकु अपि आकु अपि. अतः कमलपत्र रेकु अपि पत्रं कमलपत्रं.
पुष्प कमलपत्रे भोजन कमलपत्र भोजनमपि भवति खलु तदपि कमलपत्रम् आकु तामरा अपि तामराकु अपि तामराकु अपि तामरपुव्वु रेकु अपि तामरपुव्वु रेको अपि द्वयमपि कमलपत्रम् हाँ। इति भवति। नेन्दु अतः अत्र बालेन्दुवक्त्राणि तानि चन्द्रं दृष्ट्वा किंशुकमित्यपि वदन्ति। किंशुकं पत्रं पलाशं इत्यपि वदन्ति। किंशुकं किंशुकं पलाशवृक्षमेव किंशुकवृक्षमपि वा आचार्य? पलाशवृक्षमेव किंशुकवृक्षमपि वदन्ति वा? अतः तस्य पुष्पाणि कथं भवन्ति? पुष्पाणि अतः कथं सन्ति? बाले तानि पलाशानि वनस्थलीरूपनायिकानां नखक्षतानीव सन्ति। पुरुषैः स्त्रीणां स्तनेषु स्त्रीणां भुजेषु विविधशरीर अवयवेषु नखैः पीडयन्ति। पुरुषाः चिटन्ति। नखचिटनेन किं भवति? तत्र मुद्रा आगच्छति। तत्र रेखाः भवन्ति। रेखाः भवति आम्। नखरेखाणां मुद्राः भवन्ति शरीरे। इदानीं पलाशपत्राणि पलाशपुष्पाणि अपि इदानीं नखरेखाः इव सन्ति। नखरेखाः इव पलाशपुष्पाणि सन्ति। वनस्थली नायिकाः नायकः वसन्तः एकेन वसन्तेन नायकेन वनस्थल्याः बहवः आगताः। तासां वनस्थल्याः आगताश्चेत् वसन्तः तासां कृते नख क्षतं कुर्यात् खलु स्तनेषु कुत्रचित्। तर्हि कुत्र सन्ति इत्युक्ते एतान्येव पलाशान्येव पलाशपुष्पाण्येव पुष्पाणि नखक्षतवत् दृश्यते। पलाशान्येव नखक्षतानि अतिलोहितानि अतिरक्तवर्णानि सन्ति। नखक्षतमपि रक्तवर्णं भवति। सद्यो नखक्षतं विलम्बेन नखक्षतं न सद्यो नखक्षतं। विलम्बेन चेत् तत् रक्तवर्णता अपगच्छति। रक्तवर्णता अपगच्छति पुनः शरीरं यथावत् भवति। आम्। एतेपि कथं पीडयन्ति इत्युक्ते यथा क्षतिर्भवति यथा बाधा भवति तावत् पर्यन्तमेव पीडयन्ति, किन्तु रक्तं यथा तथा आगच्छति तथा न पीडयन्ति। तथा न पीडयन्ति। आम् आचार्य। अतः एतानि पलाशानि बालेन्दुवक्त्राणि। किञ्चित् वक्राणि सन्ति। कथं वक्राणि सन्ति? बालचन्द्रवत् वक्राणि सन्ति। अविकाशभावात् विकासः नास्ति। न विकसन्ति। इतोपि कुट्मलानि सन्ति। अतः अविकासभावात् बालेन्दुवक्त्राणि। विकासः नास्ति इति कृत्वा बालेन्दुवत् वक्राणि सन्ति। अतिलोहितानि सन्ति।
अतिलोहितानि तानि पलाशानि हाँ, वसन्तेन समागतानां वनस्थलीनां नखक्षतानीव बभूः। बभूव दृश्यते बभौ प्राकाशता, प्रकाशिता बभौ बभतुः प्राकाशेताम्, बभूः प्राकाशन्ता प्रकाशन्ता प्रकाशिంచినవి इत्यर्थः। अवगतम् आचार्य हम्म। ज्ञातम् आचार्य व्याख्यानपठनं बालेन्दुवक्त्राण्यविकाशभावात्, अविकाशभावात् अविकासभावात् पाठद्वयम्। काश्रुधातुः काश्रुधातुः अपि अस्ति। बभुः पलाशानि अतिलोहितानि सद्यो वसन्तेन समागतानां नखक्षतानीव वनस्थलीनाम्। ओहो व्याख्यायताम्। हाँ, बालेन्द्विति अविकाशभावात् निर्विकाशत्वात् मुकुलभाव उद्धेतोः भावाद्धेतोः बालेन्दुवक्राणि बालेन्दुरिव वक्राणि अतिलोहितानि अतिरिक्तानि पलाशानि अतिरक्तानि अतिरिक्तानि न। अतिरक्तानि पलाशानि किंशुकपुष्पाणि पलाशे किंशुकः पर्णः इति अमरः वसन्तेन पुंसा समागतानां संगतानां वनस्थलीनां स्त्रीणां सद्यो दत्तानि पुराणे क्वतिलौहित्य अतिलौहित्यानि भावात् अतिलौहित्याभावात्। अभावात् इति भावः अतिलौहितानि नाम अतिरक्तानि न, अतिक्रान्तरक्तानि। रक्तवर्णः अधिकः नास्ति। अधिकः नास्ति किञ्चिदेव अस्ति संस्कृते नखक्षता एवं उल्टापि अर्थः वक्तुं शक्यते। अतीव रक्तानि अतिरक्तानि, अतिक्रान्तरक्तानि अतिरक्तानि इत्यपि वक्तुं शक्यते। ओहो ओहो नखक्षतानि वा बभुः अत्र वसन्तस्य वनस्थलीनां च विशेषणसाधारण साधारण्य अन्यान्नायकव्यवहारप्रतीतेः महोदय पूर्णं समासोक्तिस्तावदस्ति समासक्तिः तावदस्ति तृतीयपर्यम् एकक्षणम्। अत्र वसन्तस्य वनस्थलीनां च विशेषण साधारण अन्य साधारण्यान्नायक परनायक प्रतीतेः व्यवहार प्रतीतेः नायक व्यवहार प्रतीतेः समासोक्तिः तावदस्ति। అటుకులుంటే ఎక్కడికైనా వెళ్ళదు. చెప్పేది వింటారా? ఈ అమ్మాయి అతను కేకేశారని అతను అడిగాడంటే ఏం తప్పులేదు ఆయన అన్నారు. అంటే వేరే వాళ్ళు అల్పాహారం అడిగారు మహోదయ, అది తీసుకువెళ్ళారు. మళ్ళీ మా అత్తగారు మళ్ళీ ఏం పర్వాలేదురా ఉన్నంతలో భగవంతుడు नखक्षतानीव इति जातिस्वरूपोत्प्रेक्ष वक्रत्वलौहित्य गुणनिमित्ता जागर्ति सा च नायकव्यवहाराश्रित समासोक्ति गर्भिण्येव उत्तिष्ठत गर्भिणीव उत्तिष्ठत
इत्युभयोः ఏకకాలతైవ అది దాన్ని అమ్మ పట్టుకుంటాడు. అవేమిటి తినడానిక విశేషణ గురుగారు జావ తాగలేదమ్మా. సామర్థ్యాదప్రస్తుతస్య ఇవాళ పెట్టే పట్టుకెళ్ళమ్మా. గమ్యత్వే మహోదయ పాలు సమాసోక్తిరిష్యత కట్టమని ఇది ఇదేం లేదు, లక్షణం. అతుకులు ఉంటే ఉండండి ఉండండి నా చెయ్యి. ఇది కూడా అందులో వచ్చా వదచ్చు. నఖక్షతానివ ఇది జాతిస్వరూపోత్ప్రేక్ష न वक्रत्वलौहित्य गुणनिमित्ता जागर्ति जातिस्वरूपे उत्प्रेक्ष सा च नायकव्यवहाराश्रितसमासोक्ति गर्भिण्येव उत्तिष्ठत. गर्भिणी इति अपि किमर्थम् आगतम् आचार्य? समासोक्ति गर्भिण्यः इति वा? गर्भिण्येवोत्तिष्ठत इत्युभयोरेककालत्या गर्भिणीव उत्तिष्ठते. समासोक्ति गर्भिणी, समासोक्ति सहितः अयम् अलङ्कारः समासोक्ति सहितः. समासोक्ति गर्भिणी इत्युक्ते समासोक्ति गर्भितः. इत्युभयोरकेकालतैव उभयोः एककालतैव इति वा? उभयोः एककालतैव इति वा आचार्य? वसन्तमपि विशेषण सामर्थ्य प्रस्तुतस्य अप्रस्तुतस्य गम्यत्वे समासोक्तिरिष्यत इति हि लक्षणम्. सम्पूर्णतया व्याकरणविशेषमिति वर्तते. विशेषणसामर्थ्यात् अप्रस्तुतस्य गम्यत्वे समासोक्तिरिष्यत इति हि लक्षणम्. हरि ओम् आचार्य. अवगतं वा? अवगतम् आचार्य. व्याख्यानं किञ्चित् व्याकरणविशेषमेव दत्तवान् इति चिन्तयामि. व्याख्याने बहु व्याकरणविशेषानि दत्तवान् इति चिन्तयामि. आमामाम्. चिन्तनस्य आचार्य. पयानि वयं त्यजामः. किमर्थमित्युक्ते तेषाम् अवगमने पुनः अधिकम् अध्ययनं करणीयम्. तदा समयः न लभ्यते. आम् आचार्य. पुनः अनन्तरश्लोकं पठामः वा पुनः पठामः आचार्य? भवान् यथा चिन्तयति तथा. एतत् श्लोकमपि अद्य पठामः. अनन्तरम् आगामि सप्ताहतः जनवरी प्रथमसप्ताहं पर्यन्तं विरामं स्वीकुर्मः वा आचार्य? स्वाति भगिनी अपि नास्ति खलु? अद्य अनन्तरं पुनः जनवरी मासे कुर्मः आचार्य. सप्ताहद्वयं विरामं स्वीकुर्मः. सप्ताहद्वयं वा त्रयं वा. लग्नद्विरेफाञ्जनभक्तिचित्रं मुखे मधुश्रीस्तिलकं प्रकाश्य रागेण बालारुणकोमलेन च्यूतप्रवालोष्टमलञ्चकार
ఏం చేస్తున్నారు? డ్రైనేజా? లగ్న ద్విరేఫ జన భక్తి చిత్రం. హరిగో లగ్న ద్విరేఫాంజన భక్తి చిత్రం ముఖే ముఖే మధుశ్రీ తిలకం ప్రకాశ్య రాగేణ బాలారుణ కోమలేన బాల అరుణ కోమలేన చూత ప్రవాలోష్టమలంచకార श्रूयते वा आचार्य? धारा सम्यक् नास्ति इति चिन्तयामि. ఇక్కడే ఉన్నారు. एनं श्रूयते वा आचार्य? ఆయన బాలారుణ కోమలేన చూత ప్రవాలోష్టమ లంచకార లగ్న చెప్తారా పెట్టాను నాకేమైనా చెప్తాను ఫోన్ పెట్టాను అట్లా లగ్న ద్విరేఫాంజన భక్తి చిత్రం లగ్న ద్విరేఫాంజన భక్తి చిత్రం ముఖే మధుశ్రీ తిలకం ప్రకాశ్య. మధుశ్రీ నామ వసంతలక్ష్మి భవద్భగిని. వసంతలక్ష్మి వసంతశోభా ఇత్యర్థః. వసంతకాలశోభా కథమస్తి इति अत्र वर्णनं क्रियते. मधुश्रीः मुखे तिलकं प्रकाश्य. मुखे नाम आरंभे. तिलकं नाम तिलकपुष्पम् एकं. तिलक इति वृक्षः. तिलक इति पुष्पम् अस्ति वा? तिलकवृक्षाः अपि भवन्ति. పంపించండి మాత అడుగు అంటే హలో చెప్పండి. తిలక వృక్షः లగ్న ద్విరేఫాంజన భక్తి చిత్రం తిలకం. ద్విరేఫాः ద్విరేఫాः భ్రమరాः. రా इत्यत्र एकः रेफः. मा रा इति अत्र द्वितीयः रेफः. अतः नंदकिशोरः अपि మీరు చేయగలేదు స్వామి అవగానే నేనే చేస్తాను నాకు గుర్తు స్వామి द्विनः దాని గురించి द्विनः इति वक्तुं शक्यते. द्वौ नकारौ यस्य स्तः सः द्विनः. ఒకసారి ఏంటంటే తప్పులు వాడితే ఫోన్ निक् नेम् एवम्
द्विनो नन्दः द्विनः एवम् अतः द्विरेफः द्विनकशरः इत्यपि वक्तुं शक्यते। द्विनः द्विवारं नकारः दकशरः दकशर इति अक्षराणि सन्ति। कस्य इति प्रहेलिकां कर्तुं शक्नुमः वयं। शक्नुमः नन्दकिशोरः इति वक्तुं। प्रभाकरोऽपि द्विरेफः। आम् प्रा इत्यत्र एकः रेफः, रा इत्यत्र एकः रेफः। द्विरेफः एवं भवान् इति साहित्य भ्रमरमेव प्रहेलिकाः भवन्ति एव। अत्र महेश्वरी अस्ति, महाशरा इत्यपि वक्तुं शक्यते। महाशरा इत्यस्य चत्वारि अक्षराणि यस्याः सन्ति सा महेश्वरी। महेश्वरी एवं मातापि द्विरेफा बाला त्रिपुरसुन्दरी। बाला त्रि इत्यत्र एकरेफा। त्रिपुर सुन्दरी त्रिरेफा आचार्य। त्रिरेफा माता त्रिरेफा। एवं वयं विनोदं कर्तुं शक्नुमः कदाचित्। एवं द्विरेफा द्विरेफा अंजनभक्तिचित्रम्। अंजनभक्तिचित्रम्। द्विरेफाणाम् अंजनभक्तिचित्रं तिलकम्। वयं तिलकं धारयामः तर्हि मुखे तिलकवर्णः किञ्चित् भिन्नः भवति। अंजनवर्णः किञ्चित् भिन्नः भवति। अतः द्विरेफरूप अंजनरेखया सहितं चित्रं तिलकं धारयति मधुः वसन्तः। अंजनरूप वसन्तः एवं धारयति। तुम्मेदलु भ्रमरः तत्र वसन्ति इति चलति इति अंजनवत् दृश्यते द्विरेफः। मधुश्रीः तिलकं प्रकाश्य। मधुश्रीः तिलकं मधु इत्युक्ते अत्र वसन्तः खलु आचार्य। आमामां मधु द्विरेफः नाम भ्रमरः। भ्रमरः अंजनवद् वर्तते, अंजनरेखा इव। तिलकं तिलकपुष्पं तिलकं मधुश्रीः इति एका नायिका। वसन्तलक्ष्मी मधुश्रीः आगता, तस्याः मुखे तिलकं नास्ति तर्हि कथं? महेश्वरी आगता तिलकं धृतवती, तिलकं स्टिक्कर् तिलकं धृतवती। तस्याः स्टिक्कर् तिलकस्य अनन्तरम् अन्य तिलकमपि योज्यते तर्हि द्विरेफाः काटुकरेखाः अपि कर्तव्याः। तदा सम्यक् भवति। केवलं स्टिक्कर् धार्यतां, चिन्ता नास्ति, किन्तु किञ्चित् अधः गन्धं वा कुङ्कुमं वा वयं कुर्यामः चेत् सम्यक् भवति। तिलकधारणार्थं 5 निमेषकाः समयः लभ्यन्ते, सम्यक् अस्ति वा न वा इति। किन्तु कुङ्कुमधारणार्थं समयः न लभ्यते। लोकः अतः महोदय हरि ओम्।
యావత్ వదత్వం కదా. పాప బాగుందా? రాగేణ బాలారుణ కోమలేన. రాగేణ ఉమ్, శూత ప్రవాలోష్టం అలంచక. ఏవం తిలకం ధారయిత్వా అనంతరం కిం కర్తవ్యం? ఓష్ఠః అపి అలంకరణీయ. ఉమ్, రాగः प्राचीनकालेऽपि वर्तते, एतत् नास्ति इति न। स्टिकर्स् अपि सन्ति, अतः चिन्तां न करोतु वत्से। किन्तु कुङ्कुमम् अपि धारणीयम्। अथवा तत् किम् अञ्जनं वा धारणीयं। नेत्रयोर्मध्ये अञ्जनं, सौवीर अञ्जनं, कृष्णवर्ण अञ्जनं, काटुक. काटुकापि तिलकं धर्तुं शक्यते। కాటుకనే తిలకం లాగా. బాలారుణ కోమలేన. అష్టశతం. అందుందా నెంబర్ చెప్తారా? అధికం పూరయేతు గమనాగమనయోః మిలిత్వా. ఆ. 9100. అది తెలుగులో కానీ సంస్కృతంలో కానీ చెప్పండి. 100. 91 అన్నారా? 91 91 91 00 8 1 9 1. హలో 91 5 6 5 6. శ్రీ శ్రీ రిజల్ట్ చాలా ఉంటాయమ్మా. రిజల్ట్. వ్యాఖ్యానం పఠామः ఆచార్య. పఠతు. మధుశ్రీः వసంతలక్ష్మి లగ్నద్విరేఫాంజన భక్తి చిత్రం. లగ్నద్విరేఫో ఏవ అంజన భక్తయః. అంజలరచనాస్తాభిశ్చిత్రం చిత్రవర్ణం తిలకం. పుష్ప విశేషమేవ తిలకం విశేషకం. ముఖం ప్రారంభస్తస్మిన్నేవ ముఖే వక్త్రే ప్రకటవ్య బాలారుణ కోమలేన బాలార్క సుందరేణ రాగేణ అరుణిభ్రాతయేనైవ లాక్షారాగేణ శూతప్రవాల ఓష్ఠస్థం శూతప్రవాలోష్ఠం అలంచకార ప్రసాదయామాస. అత్ర రూపకాలంకారः. డబ్బులు అవగతమాచార్య. పునః పఠామः ఆచార్య. అదే సమాప్యామः वा? పఠతు, एकवारं पठतु. మధుశ్రీः వసంతలక్ష్मीः లగ్నద్విరేఫాంజన భక్తి आगता. वसन्तलक्ष्मीः आगता. तस्याः मुखे तिलकं भवेद् वा न वा? भवेत्. अतः तिलकं प्रकाशितवती. कीदृशं तिलकं प्रकाशितवती? द्विरेफ अंजन वसन्तलक्ष्मी तिलकं तिलकपुष्पं श्वेतं भवति. నువ్వుల చెట్టు కూడా పువ్వులు తెల్లగా ఉంటాయి. నువ్వుల చెట్లకు పూలు తెల్లగా ఉంటాయి. హరి ఓం. ఆచార్య. తత్
అంటే తెల్లటి బొట్టు పెట్టుకుందన్నమాట. మరి దానికి కింద ఒక చిన్న రేఖ కూడా ఉండాలి, ఒకటి ఉండకు. ఇదేమో స్టిక్కర్ లాగా ఉంది, నువ్వుల పువ్వు. దాని క్రింద కాటుక రేఖ. కథం అంజన భక్తి అంజన భక్తి చిత్రం తిలకం ప్రకాశ్య అనంతరం రాగేణ బాలారుణ కోమలేన రాగేణ బాలసూర్య భవతి. బాలసూర్య కోమల బాలారుణ కోమలేన రాగేణ చూత ప్రవాల ఓష్టం చూక్షస్య చూతవృక్షస్య ప్రవాల నూతన పత్రం మామిడి చిగురు చూత ప్రవాల ఓష్టం వసంతలక్ష్మ్యాః ఓష్టం కిం చూత ప్రవాలమేవ. తస్య రాగः భవేద్వా न वा? తత్ కిమ్ ఇత్యుక్తే ఉదయసూర్య రాగ ఏవ రాగ. సూర్యస్య ఉదయ రేఖ, ఉదయ కాంతి రేఖ తదేవ ఓష్టస్య వర్ణలేపనం. కింవపి భాషాయాం కలర్ అంటారా, ఏమంటారు? లిప్స్ లిప్స్టిక్ కహ ఇత్యుక్తే బాలారుణ కోమలేన రాగేణ, బాలారుణస్య కోమలేన రాగేణ. అలంచకార చూత ప్రవాలోష్టం అలంచకార మధుశ్రీ. మధుశ్రీ వసంతలక్ష్మీ ఏవం వేషం ధారితవతి. జ్ఞాతం వా? జ్ఞాతం ఆచార్య, ధన్యవాదः ఆచార్య. पुनः जनवरी मासे कुर्मः आचार्य पुनः पाठं. व्याख्यानं पठति वा अनन्तरं वा? अनन्तरं पठामः आचार्य, समयम् अभवत् आचार्य. शुभं भवतु. धन्यवादः आचार्य, नमस्कारः. भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् भवेत्. ओम शांति शांति शांति. धन्यवादः आचार्य, नमस्कारः आचार्य. धन्यवादः. अस्तु वा? अस्तु आचार्य, धन्यवादः आचार्य, नमस्कारः.